गोमाताये नमः श्रद्धे नमः धेनवे नमो नमः ओम सर्वचरार्थे ध्यानविश्वं रहित्वा गोमाता सर्वपूज्या सकलदेवगणा सर्वगात्रेषु तिष्ठेत् सेवायं सर्वसिद्धिः भवति सकलं सर्वकामांश्च लोकान् समस्तलोकभूमि वसति च ऋषयः सर्वसिद्धे प्रदात्रे तस्मात् सर्वानिश्च पूज्या भयताम् गोमाता नित्यं ध्यायेत्। ओम गांगवे नमो नमः पाद्यवर्गमाज मधुवर्गं पुनराजमनं स्नानं गन्धसंयुक्तभ्यां पूजाय ओम धूमेवैवेद्यं समर्पयामि आत्मनिष्ठा ध्यानविष्णुर्हित्वा ओम भूर्भुवस्व नारायणं नमस्कृत्यं देवदेवं महेश्वरम् गोशावित्रे प्रवक्ष्यामि व्यासेन परिभाषिता गोसूत्रयोगीवच्यो ब्रह्मादीनशिरो स्कन्धे ललाटे चतुष्षड्भुजा कर्णयो चश्विनो देवो चक्षुषो ऋषिभास्करो कण्ठे सोमारुतो देवो जिह्वायां बृहस्पति कण्ठे तो वर्णो राजा हृदये अभ्यकार रूदरी तुरी देवी सौसैलवरकारणः उर्गुश्चावसवो देवो जङ्गयो गरुडाशनः कुक्षित्रयो नक्षत्राणि पृष्ठे वैवस्वतस्थिता आदित्यरश्मयः सर्वः सन्धेषु च सदा स्थिताः सुन्दरी सर्वतीर्थानि पुत्रेण जन्मविस्मया पूरिषि वसते लक्ष्मी पवित्रे कर्णाय च चतुर्दश सत्यकानि पत्नगे भुवनानि च शृङ्गायुश्च तयोर्मध्ये